कह कष्टे स्थितः पठनानंद हेतुः एकः लता वृक्षम् आरोहति स्म। वृक्षे अनेके खगाः वसन्ति स्म। एषा लता शीघ्रमेव वृद्धिं प्राप्स्यति। पश्चात् युयम् एतां लताम्। एषा लता वृक्षस्य उपरि आगमिष्यति। यदि सा लता उपरि आगमिष्यति तेन किं भविष्यति? एतया लतया कोऽपि जनः सरलतया वृक्षस्य उपरि आगत्य अस्माकं नाशं करिष्यति। एतत् तु न भविष्यति। अधुना एषा लता कोमला अस्ति। वयं सरलतया अस्याः नाशं कर्तुं समर्थः। यदा लता वृद्धिं प्राप्स्यति तदा द्रक्ष्याम्। अन्यस्मिन् दिने एकः व्याधः तत्र आगच्छति। सः वृक्षे खगान् पश्यति। खगान् दृष्ट्वा सः कथयति, अत्र तु अनेके खगाः सन्ति। सः लतायाः सहायतया वृक्षम् आरोहति। सः सर्वान् खगान् जाले बद्ध्वा नयति। अतः सत्यं कथयन्ति नीतिकारः, यः हितकामानां मित्राणां कथनानि न आकर्णयति सः कष्टे स्थितः भवति।